नमस्ते प्रिय प्रेक्षकाः समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी समाधानपरस्य आणवोर्जस्य उपयोगार्थं भारतराष्ट्राय युरेनियम नाम धातुः प्रदातुम् ऑस्ट्रेलिया राष्ट्रं सन्नद्धं भवतीति उभयोः प्रधानमन्त्रिणोः समारोहे प्रख्यापतयः स्म। भारतराष्ट्र प्रधानमन्त्री श्री नरेन्द्रमोदी महोदयः ऑस्ट्रेलियन राष्ट्र प्रधानमन्त्री श्री आंटनी आल्बनीस् महोदयस्य च सानिध्ये कृतसमारोहे एव ईदृशः निर्णयः करोति स्म। 15-द्विसहस्रवर्षस्य आणवसहकारी व्यवस्थाद्वारा समाधानपरेषु कार्येषु युरेनियम धातोः उपयोगः कर्तव्यः। अधुना भारतराष्ट्रं च युरेनियम धातोः आवश्यकार्थं कजाकिस्तान, रशिया, फ्रांस, कनाडा राष्ट्रेभ्यः युरेनियम धातुः सम्पादयति। भारतराष्ट्रे च युरेनियम कॉर्पोरेशन ऑफ इंडिया परिमितरीत्या झारखंड, आंध्र राज्येषु च खननं करोति। तद् अपर्याप्तं भवति च। विश्वस्य युरेनियम सञ्चयस्य 30% ऑस्ट्रेलिया राष्ट्रस्य अधीने एव वर्तते। विदेश निक्षेपकान् आकृष्टुं कुवैत राज्याधिकारिभिः आरब्ध 15-वर्षदैर्घ्ययुक्ता गोल्डन विसा अथवा सुवर्ण प्रवेशानुमतिः लुलु ग्रुप स्थापकः श्री यूसुफ अली महोदयः लब्धवान् अस्ति। कुवैत राजधान्यां बयान राजप्रसाद अङ्गणे संजाते समारोहे कुवैत गृहमंत्री श्री शेख फहद यूसुफ महोदयः सुवर्ण प्रवेशानुमतिः श्री यूसुफ अली महोदयं प्रति समर्पितवान् खलु। UAE, बहरीन, ओमान, खत्तर, सऊदी राष्ट्रेभ्यः सुवर्ण प्रवेशानुमतिः सम्पादितः श्री यूसुफ अली कुवैत गोल्डन विसा लब्ध्यानन्तरं सर्वासु GCC राष्ट्रेभ्यः गोल्डन विसा लब्धवान् प्रथम विदेश निक्षेपकः भवति। धन्यवादः।